श्रीमद्वाल्मीकि रामायणम् श्री सीतारामचन्द्राभ्यां नमः। युद्धकाण्डम् द्वितीयः सर्गः। सुग्रीवेण श्रीरामस्य प्रोत्साहनम्। तन्तु शोकपरिद्योनं रामं दशरथात्मजम् उवाच वचनं श्रीमान् सुग्रीवः शोकनाशनं। किं त्वया तप्यते वीर यथान्याप्राकृतस्तथा मैवं भोस्त्यज सन्तापं कृतघ्नम् इव सौहृदं। सन्तापस्य च ते स्थानं न हि पश्यामि राघव। प्रवृत्तौ उपलब्धायां ज्ञाते च निलये रिपोः। मतिमान् शास्त्रवित् प्राज्ञा पण्डितश्चासि राघव। त्यजेमां प्राकृतां बुद्धिं कृतात्मेवार्थदूषिणीं। समुद्रं लङ्घयित्वा तु महानक्रसमाकुलं। लङ्कामारोहयिष्यामो हनिष्यामश्च ते रिपुम्। निरुत्साहस्य दीनस्य शोकपर्याकुलात्मनः। सर्वार्थाभ्यवसीदन्ति व्यसनं चाधिगच्छति। इमे शूरा समर्थाश्च सर्वतो हरियोथपाः। त्वत्प्रियार्थं कृतोत्साहः प्रवेष्टुमपि पावकम्। येषां हर्षेण जानामि तर्कश्चापि दृढो मम। विक्रमेण समानेष्ये सीतां हत्वा यथा रिपुं। रावणं पापकर्माणं तथा त्वं कर्तुमर्हसि। सेतुरत्र यथा बध्येत् यथा पश्येम तां पुरीं। तस्य राक्षसराजस्य तथा त्वं कुरु राघव। दृष्ट्वा तां हि पुरीं लङ्कां त्रिकूटशिखरे स्थितां। हृतं च रावणं युद्धे दर्शनादवधारय। अबद्ध्वा सागरे सेतुं घोरे च वरुणालये। लङ्कां न मर्दितुं शक्या सेन्द्रैरपि सुरासुरैः। सेतुबन्धा समुद्रे च यावल्लङ्का समीपतः। सर्वं तीर्णं च मे सैन्यं जितमित्युपधारय। इमे हि समरे वीरा हरया कामरूपिणः। तदलं विक्लवां बुद्धिं राजन् सर्वार्थनाशिनीं। पुरुषस्य हि लोकेऽस्मिन् शोकाशौर्यापकर्षणः। यत्तु कार्यं मनुष्येण सौटीर्यमवलम्ब्यताम्। तदलङ्करणायैव कर्तुर्भवति सत्वरम्। अस्मिन् काले महाप्राज्ञ सत्त्वमातिष्ठ तेजसा। शूराणां हि मनुष्याणां तद्विधानां महात्मनां। विनष्टे वा प्रणष्टे वा शोका सर्वार्थनाशनः। तत्त्वं बुद्धिमतां श्रेष्ठः सर्वशास्त्रार्थकोविदः। मद्विधैः सचिवैः सार्धमरिं जेतुं समर्हसि। न हि पश्याम्यहं कञ्चित् त्रिषु लोकेषु राघव। गृहीतधनुषो यस्ते तिष्ठेदभिमुखो रणे। वानरेषु समासक्तं न ते कार्यं विपत्स्यते। अचिराद्रक्ष्यसे सीतां तीर्त्वा सागरमक्षयम्। तदलं शोकमालम्ब्य क्रोधमालम्ब भूपते। निश्चेष्टा क्षत्रिया मन्दा सर्वे चण्डस्य बिभ्यति। लङ्घनार्थं च घोरस्य समुद्रस्य नदीपते। सहास्माभिर्होपेता सूक्ष्मबुद्धिर्विचारय। लङ्घिते तत्र तैः सैन्यैर्जितमित्येव निश्चिनु। सर्वं तीर्णं च मे सैन्यं जितमित्यवधार्यताम्। इमे हि हरया शूरा समरे कामरूपिणः। ताम्रीन्विधमिष्यन्ति शिलापादपवृष्टिभिः। कथञ्चित् परिपश्यामि लङ्घितं वरुणालयम्। हतमित्येव तं मन्ये युद्धे शत्रुनिबर्हण। किमुक्त्वा बहुधा चापि सर्वथा विजयी भवान्।
निमित्तानि च पश्यामि मनो मे संप्रहृष्यति। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे द्वितीयः सर्गः। तृतीयः सर्गः लङ्काया दुर्गद्वार सैन्यविभाग संक्रम प्रभृतीनि वर्णयित्वा तत्र वानरसेना प्रस्थापनाय हनुमता श्रीरामं प्रति प्रार्थना। सुग्रीवस्य वचा श्रुत्वा हेतुमत्परमार्थवत् प्रतिजग्राह काकुत्स्थो हनुमन्तमथाब्रवीत्। तपसा सेतुबन्धेन सागरोक्षोषणेन च सर्वथापि समर्थोऽस्मि सागरस्यास्य लङ्घने। कतिदुर्गाणि दुर्गाया लङ्कायास्तद्ब्रवीष्व मे। ज्ञातुमिच्छामि तत्सर्वं दर्शनादिव वानर। बलस्य परिमाणं च द्वारदुर्गक्रियामपि गुप्तिकर्म च लङ्काया रक्षसां सदनानि च। यथा सुखं यथावच्च लङ्कायामसि दृष्टवान्। सर्वमाचक्ष तत्त्वेन सर्वथा कुशलो ह्यसि। श्रुत्वा रामस्य वचनं हनुमान् मारुतात्मजः वाक्यं वाक्यविदां श्रेष्ठो रामं पुनरथाब्रवीत्। श्रूयतां सर्वमाख्यास्ये दुर्गकर्मविधानतः। गुप्ता पुरी यथा लङ्का रक्षिता च यथा बलैः। राक्षसाश्च यथा स्निग्धा रावणस्य च तेजसा। परां समृद्धिं लङ्काया सागरस्य च भीमताम्। विभागं च बलौघस्य निर्देशं वाहनस्य च। एवमुक्त्वा कपिश्रेष्ठः कथयामास तत्त्वतः। हृष्टप्रमुदिता लङ्का मत्तद्वीपसमाकुला। महती रथसम्पूर्णा रक्षोगणनिषेविता। दृढबद्धकपाटानि महापरिघवन्ति च। चत्वारि विपुलान्यस्या द्वाराणि सुमहान्ति च। तत्रेषुपलयन्त्राणि बलवन्ति महान्ति च। आगतं प्रतिसैन्यं तैस्तत्र प्रतिनिवार्यते। द्वारेषु संस्कृता भीमा कालाय समयासिता। शतसो रचिता वीरैः शतघ्नो रक्षसां गणैः। सौवर्णस्तु महास्तस्या प्राकारो दुष्प्रदर्शनः। मणिविद्रुमवैदूर्यमुक्ता विरचितान्तरः। सर्वतश्च महाभीमा शीततो या महाशुभा। अगाधाग्राहवत्यश्च परिखा मीनसेविता। द्वारेषु तासां चत्वारा सङ्क्रमा परमायता। यन्त्रैरुपेता बहुभिर्महद्भिर्गृहपङ्क्तिभिः। त्रायन्ते सङ्क्रमास्तत्र परसैन्यागते सति। यन्त्रैस्तैरवकीर्यन्ते परिखासु समन्ततः। एकस्त्वकम्प्यो बलवान् सङ्क्रमासु महादृढः। काञ्चनैर्बहुभिस्तम्भैर्वेदिकाभिश्च शोभितः। स्वयं प्रकृतिमापन्नो युयुत्सु राम रावणः। उत्थितश्चाप्रमत्तश्च बलानाम् अनुदर्शने। लङ्का पुनर्निरालम्बा देवदुर्गा भयावहा। नादेयं पार्वतं वान्यं कृत्रिमं च चतुर्विधम्। स्थिता पारे समुद्रस्य दूरपारस्य राघव। नौपथश्चापि नास्त्यत्र निरुद्देशश्च सर्वतः। शैलाग्रे रचिता दुर्गा सा पूर्देव पुरोगपमा। वाजिवारणसम्पूर्णा लङ्का परमदुर्जया। परिखाश्च शतघ्नश्च यन्त्राणि विविधानि च। शोभयन्ति पुरीं लङ्कां रावणस्य दुरात्मनः। अयुतं रक्षसामत्र पूर्वद्वारं समाश्रितं। शूलहस्ता दुराधर्षा सर्वे खड्गाग्रयोधिनः। नियुतं रक्षसामत्र दक्षिणद्वारमाश्रितं। चतुरङ्गेण सैन्येन योधास्तत्राप्यनुत्तमा। प्रयुतं रक्षसामत्र पश्चिमद्वारमाश्रितं। चर्मखड्गधरा सर्वे तथा सर्वास्त्रकोविदा। निर्बुधं रक्षसामत्र उत्तरद्वारमाश्रितं। रथिनश्चाश्ववाहाश्च कुलपुत्रासु पूजिता। शतशोऽथ सहस्राणि मध्यमं स्कन्धमाश्रिता।
यातुधाना दुराधर्षा साग्रकोटिश्च रक्षसां ते मया सङ्क्रमा भग्ना परिखाश्चावपूरिता दग्धा च नगरी लङ्का प्राकाराश्चावसादिता बलैकदेशा क्षपितो राक्षसानां महात्मनां येन केन तु मार्गेण तराम वरुणालयं हतेति नगरी लङ्का वानरैरुपधार्यताम् अंगदो द्विविदो मैन्दो जाम्बवान् पनसो नलः नीलासेनापतिश्चैव बलशेषेण किं तव प्लवमाना हि गत्वा त्वां रावणस्य महापुरीं सपर्वतवनां भित्त्वा सखातां च सतोरणां सप्राकारां सभवना मानयिष्यन्ति राघव एवमाज्ञापय क्षिप्रं बलानां सर्वसंग्रहं मुहूर्तेन तु युक्तेन प्रस्थानमभिरोचय। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 3 सर्गः। जय श्री राम।